पूर्वस्मिन् अधिकरणे यत्र अन्वयक्लेशः जातः तत्र किञ्चित् अध्याहृत्य योजनीयम्, अन्यागतिर्नास्ति। सर्वाणि व्याख्यानानि दृष्टानि, तथापि पश्यन्तु अत्र सूत्रव्याख्यानं नास्ति इदं। कथमासीत् पङ्क्तिः, स्यादेतत् कार्यस्य चेत् कारणाधीनत्वम् अम्बरान्तधृतिरभ्युपगम्यते इति अस्ति। तर्हि कार्यनिष्ठं यत् कारणाधीनत्वं, कार्यस्य कारणाधीनत्वम् इति न्यायमादाय अम्बरान्तधृतिः अभ्युपगम्यते। तथा कार्यस्य कारणाधीनत्वम् इति न्यायमादाय अम्बरान्तधृतिरभ्युपगम्यते चेत्, अम्बरान्तधृतिः इत्यस्य अर्थस्तु कारणनिष्ठं विधारकत्वमेव, तदेव तत्र सूत्र एवं धारकत्वमेव। अस्तु, एवं किञ्चित् तथा अन्यागतिर्नास्ति, किञ्चित् अध्याहृत्य योजनीयं तावदेव। अस्तु, न तत् स्थापनेनापि प्रयोजनं नास्ति, अर्धविरामस्थापनेनापि तत्र अन्वयो न भवति, तत् योजनीयं किञ्चित् तावदेव। अग्रिम अधिकरणम् ईक्षति कर्मव्यपदेशात् सः इति सूत्रम्। ईक्षति कर्मव्यपदेशाधिकरणम्, ईक्षति कर्मव्यपदेशाधिकरणम् इति व्यवहारः। प्रश्नोपनिषत्सन्दर्भः विचार्यते। इदं वाक्यं तत्र यः पुनरेतं त्रिमात्रेण ओमित्येतेन एतेनैव अक्षरेण परं पुरुषमभिध्यायीत इत्यादि वाक्यं विषयः। यः पुनरेतं त्रिमात्रेण ओमित्येतेनैव अक्षरेण परं पुरुषमभिध्यायीत इति वाक्यं विषयः। अत्र परमात्मा नाम त्रिमात्रेण ओम् इत्येतेन इत्युक्ते ओङ्कारम् अवलम्ब्य उपासनं विधीयते। तत् परमात्मनः उपासनं वा अथवा हिरण्यगर्भस्य उपासनं वा इति संशयः। परब्रह्मणः उपासनं वा अथवा अपरब्रह्मणः उपासनं वा इति संशयः। कुतः संशयः इत्युक्ते तत्र उपक्रमे पश्यतु, एतद्वै सत्यकाम परञ्च अपरञ्च ब्रह्म यदोङ्कारः तस्मात् विद्वान् एतेनैव आयतनेन एकतरमन्वेति इत्यस्ति। एतद्वै सत्यकाम, सत्यकामः पृच्छति, तस्मै उत्तरं ददाति, परञ्च अपरञ्च ब्रह्म यद् ओङ्कारः, ओङ्कारः परञ्च अपरञ्च ब्रह्म इत्यस्य अर्थः कः? तत्र तादात्म्येन परं ब्रह्मापि चिन्तनीयं, चिन्तयितुं शक्यते, अपरं ब्रह्मापि चिन्तयितुं शक्यते। यथाक्रमं परब्रह्मोपासनस्य परब्रह्मप्राप्तिः फलम्, अपरब्रह्मोपासनस्य अपरब्रह्मप्राप्तिः फलम् इति प्रतीयते खलु। तर्हि न अस्तु, केन क्रममुक्तिरेव उच्यते, क्रममुक्तिरेव उच्यते। तथापि परब्रह्मप्राप्तिः इत्युक्ते ब्रह्मलोकं गत्वा अनन्तरं परब्रह्म तत्त्वसाक्षात्कारः इत्येव। अस्तु, इदानीं निर्गुणोपासनं, निर्गुणब्रह्म अत्र विवक्षितं, परं ब्रह्म इत्यनेन निर्गुणं ब्रह्म विवक्षितम् इति ज्ञायते। कथम् इत्युक्ते किमपि विशेषणं तत्र नोक्तं। परं ब्रह्म इति कथनेन निर्गुणम् इति न लभ्यते। परं ब्रह्म इत्युक्ते सगुणमपि परं ब्रह्मैव। न लभ्यते इति। अपरं ब्रह्म इत्युक्ते हिरण्यगर्भः, अपरं ब्रह्म इत्यनेन हिरण्यगर्भः स्वीक्रियते। परब्रह्म इत्युक्ते सगुणं वा निर्गुणं वा भवेत्, द्वयमपि परं ब्रह्मैव। उपनिषत्सु तथैव व्यवहारः। परब्रह्म इत्युक्ते निर्गुणम् इति न लभ्यते। अतः अपरं ब्रह्म इत्यनेन सगुणं, परं ब्रह्म इत्यनेन निर्गुणम् इति न मन्तव्यम्। परन्तु वक्तुं शक्यते परत्वापरत्वम्। इदानीं परं ब्रह्म तदर्थमेव मया उक्तम् अपरं ब्रह्म इत्युक्ते
निर्गुणं केनचित् अभिप्रायेण ग्रहीतुं शक्यते सगुणम् अपरं ब्रह्म इत्यनेन सगुणं परं ब्रह्म इत्यनेन निर्गुणं केनचित् रूपेण तस्य अधिष्ठानत्वात् परत्वम् इति स्वीकर्तुं शक्यते तथापि उपनिषत्सु तथा व्यवहारो नास्ति इति वदामि नास्ति नास्त्येव अपरं ब्रह्म इति हिरण्यगर्भः इति प्रसिद्धिः परं ब्रह्म इत्युक्ते सगुणं वा निर्गुणं वा सगुणनिर्गुणसाधारण्येन परब्रह्म इत्येव व्यवहारः परमात्मा परब्रह्म परमात्मा इत्युक्ते निर्गुणः इति न लभ्यते सगुणोपि भवेत् निर्गुणोपि भवेत् यत्र गुणनिर्देशो नास्ति तत्र निर्गुणः यत्र गुणनिर्देशो वर्तते तत्र सगुणः तावदेव अत्र तु गुणनिर्देशो नास्ति इति कृत्वा निर्गुणं गृह्यते तावदेव एवम् इदम् अवगन्तव्यम् एवञ्च अस्मिन् उपक्रमवाक्ये प्रकरणस्य उपक्रमः अयं विषयवाक्यं न इदं परन्तु तत्र किं जातम् एतद्वै सत्यकाम परञ्च अपरञ्च ब्रह्म यद् ओङ्कारः ओङ्कार एव इति कथनेन किं लभ्यते तत्र ओङ्कारम् अवलम्ब्य ध्यातव्यः परञ्च ध्यातव्यं परं ब्रह्म अपरं ब्रह्म च प्रत्येकं प्रत्येकं फलं बोध्यते एतेनैव आयतनेन आम् नास्ति नास्ति भिन्नमेव उपासनं परब्रह्मोपासनम् अन्यत् अपरब्रह्मोपासनम् अन्यत् तेन किं भवति फलं च भिद्यते एतेनैव आयतनेन आयतनं नाम आलम्बनम् ओङ्कारः तेन किं भवति एकतरमन्वेति द्वयोर्मध्ये एकं परब्रह्म वा अपरब्रह्म वा प्राप्नोति इति तर्हि परब्रह्मप्राप्तिः अपरब्रह्मप्राप्तिः तद्वयमपि अत्र उपक्रमवाक्ये निर्दिष्टमस्ति द्वयोरपि परब्रह्मणः अपरब्रह्मणः हिरण्यगर्भस्य द्वयोरपि अत्र निर्देशो वर्तते तर्हि अत्र पश्यन्तु रत्नप्रभां पठामि अत्र त्रिमात्रेण ओङ्कारेण त्रिमात्रेण इत्यस्ति एकमात्रकः एकमात्रस्य उपासनं द्विमात्रस्य द्वयमपि उक्त्वा अनन्तरं त्रिमात्रस्य उक्तं यो हि आकारादिमात्रत्रये मात्रात्रये एकस्याः मात्रायाः तत्र मात्रा इत्यनेन ओङ्कारस्य अकारः उकारः मकारः एते वर्णाः अत्र विवक्षिताः कालविशेषः न एते वर्णाः विवक्षिताः तत्र यो हि अकारादिमात्रात्रये एकस्याः मात्रायाः आकारस्य ऋष्यादिकं जागृतादिविभूतिं च जानाति तेन सम्यक् ज्ञाता एकमात्रा इत्युक्ते उपासनार्थं यत् ज्ञातव्यं ऋष्यादिकं ज्ञातव्यं तत्र कालः तस्य विभूतिः एतत् सर्वं तत्र द्रष्टव्यं तैत्तिरीये अस्ति एकमात्रा यस्य ओङ्कारस्य सः एकमात्रः एका मात्रा यस्य ओङ्कारस्य सः एकमात्रः ओङ्कारः एवं तदुक्तम् एवं मात्राद्वयम् अनन्तरम् उक्तं मात्राद्वयस्य सम्यक् विभूतिज्ञाने द्विमात्रः तथा त्रिमात्रः एवञ्च किं जातम् एकमात्रोपासनं द्विमात्रोपासनम् एकमात्रस्य ओङ्कारस्य उपासनं द्विमात्रस्य ओङ्कारस्य उपासनं वस्तुगत्या तत् कर्तव्यमिति न सः अर्थवादः एवं तदेव सः अर्थवादः एवं तावदेव एवं स्तुत्यर्थमेव त्रिमात्रस्य ओङ्कारस्य उपासनविधानायैव तद्वयम् उक्तं तथैव ओहो परन्तु तद् उक्तमस्ति उक्त्वा अनन्तरं यः पुनरेतं त्रिमात्रेण इत्यादिना इदम् आरभ्यते अत्र त्रिमात्रस्य ओङ्कारस्य उपासनेन यः पुनरेतं त्रिमात्रेण ओम् इत्येतेनैव अक्षरेण परं पुरुषम् अभिध्यायित सः किं सः सामभिरुन्नीयते ब्रह्मलोकं सः एतस्मात् जीवघनात् परात् परं पुरुषयं पुरुषमीक्षते एवम् उक्तमस्ति यः एवं त्रिमात्रेण ओङ्कारेण ओम् इत्येतेनैव अक्षरेण परं पुरुषम् अभिध्यायीत सः सामभिः ब्रह्मलोकम् उन्नीयते
अनन्तरं सः एतस्मात् जीवघनात् परात् परं पुरुषयं पुरुषम् ईक्षते फलं च उक्तं। तर्हि इदम् एतत् सर्वम् आदाय इदानीं चिन्तनीयमस्ति इदं परब्रह्मोपासनं वा अथवा हिरण्यगर्भस्य उपासनं वा इति। तत्र पूर्वपक्षी मन्यते अत्र हिरण्यगर्भ एव अत्र उपास्यः। किम् अस्मिन् वाक्ये परं ब्रह्म अभिध्यातव्यम् उपदिश्यते आहोस्वित् अपरमिति। एतेनैव आयतनेन परम् अपरं च एकतरमन्वेति इति प्रकृतत्वात् संशयः। द्वयमपि प्रकृतं, परं ब्रह्म अपि प्रकृतम् अपरं च प्रकृतमिति कृत्वा संशयः। तत्र अपरमिदं ब्रह्मेति प्राप्तं। तर्हि पूर्वपक्षः क्रियते अपरं ब्रह्मैव अत्र उपास्यम् इति पूर्वपक्षः। कस्मात्? स तेजसि सूर्ये सम्पन्नः स सामभिरुन्नीयते ब्रह्मलोकम् इति च तद्विदः देशपरिच्छिन्नस्य फलस्य उच्यमानत्वात् इति। देशपरिच्छिन्नं फलम् अत्र उच्यते उपासनायाः फलं। सः सामभिरुन्नीयते ब्रह्मलोकम् इत्युक्तं, स तेजसि सूर्ये सम्पन्नः इत्युक्तम् इत्यादिना लोकान्तरगतिः उच्यते, ब्रह्मलोकगतिः उच्यते। तर्हि ब्रह्मलोकं प्राप्य भोक्तव्यं किमपि फलम् अत्र अस्ति इति ज्ञायते। ब्रह्मलोकस्य स्वामी भवति हिरण्यगर्भः, तर्हि तस्य उपासनेन तस्य लोकं प्राप्नोति इति तु उचितम्। आम्, परब्रह्म इत्युक्ते पदस्य अर्थो न। आम्, एवं एवं अस्मिन् विषयवाक्ये यः पुनरेदं परम् उपासीत इत्यस्यापि अपरं ब्रह्म उपासीत इत्येव अर्थः इति प्राप्तमिति उच्यते। कुत्र कुत्र कस्मिन् वाक्ये? अस्मिन् विषयवाक्ये यः पुनरेतं त्रिमात्रेण ओम् इत्येतेनैव अक्षरेण परं पुरुषमभिध्यायीत। तत्र परः पुरुषः इत्यनेन हिरण्यगर्भः स्वीकर्तव्यः। सोऽपि कयाचित् अपेक्षया परः भवति इति। तत्र न, तत् इदानीं केवलं प्रकरणस्य आरम्भः तावदेव। तत्र द्वयोरपि प्रकृतत्वमस्ति इति ज्ञायते। तस्मात् अत्र द्वयोरपि उपासनं विधातुं शक्यते इति स्थिते अत्र किं प्रत्येतव्यम् इत्युक्ते अपरब्रह्मण एव इदम् उपासनं। तत्र किं लिङ्गम् इति चेत् देशपरिच्छिन्नं फलं श्रूयते। परब्रह्मोपासकानां तु अत्र यः साक्षात्कारश्च उच्यते, परात् परं पुरुषयं पुरुषम् ईक्षते इति। अत्र पश्यतु, ब्रह्म परं ब्रह्म इति निर्दिष्टं परं ब्रह्म कीदृशम् इत्युक्ते निर्गुणपरं ब्रह्म। निर्गुणं ब्रह्म अत्र उपास्यत्वेन निर्दिष्टम् इति वक्तव्यं सिद्धान्तिना। तथा सति सिद्धान्तिनां मतं न सिद्ध्यति इति पूर्वपक्षी आपादयति। कुतः? निर्गुणब्रह्मविषयकसाक्षात्कारः अत्र फलत्वेन उच्यते। परात् परं पुरुषयं पुरुषमीक्षते इत्यस्ति फलम्। ईक्षते साक्षात्कारं प्राप्नोति इति। परब्रह्मसाक्षात्कार एव उपासनायाः फलम् इति यदा वक्तव्यं, परब्रह्मसाक्षात्काराय लोकान्तरं गन्तव्यम् इति असङ्गतम्। अतः पूर्वपक्षः क्रियते अपरं ब्रह्मैव अत्र उपास्यम्। अपरब्रह्मस्तु ब्रह्म तु ब्रह्मलोकस्य अधिपः, तर्हि सम्यक् सङ्गच्छते, तस्य उपासनं कृत्वा ब्रह्मलोकं गच्छति। तर्हि परिच्छिन्नदेशकं फलं तत्र उपपादयितुं शक्यते इति पूर्वपक्षिणां युक्तिः। पश्यतु, न हि परब्रह्मवित् देशपरिच्छिन्नं फलम् अश्नुवीत इति उक्तं सर्वगतत्वात् परस्य ब्रह्मणः। परस्य ब्रह्मणः सर्वगतत्वात् तस्य साक्षात्काराय लोकान्तरं गन्तव्यमिति नास्ति। अत्र ब्रह्म समश्नुते, इहैव साक्षात्कारं प्राप्तुं शक्नोति किल इति। ननु शङ्का, अपरब्रह्मपरिग्रहे परं पुरुषमिति विशेषणं नोपपद्यते इति। परं पुरुषमभिध्यायीत इति अस्ति विषयवाक्ये। यः पुनरेतं त्रिमात्रेण ओम् इत्येतेनैव अक्षरेण परं पुरुषमभिध्यायीत। परम् इति विशेषणं, परं पुरुषमिति विशेषणं कथम् उपपद्यते चेत् नैषदोषः, पिण्डापेक्षया प्राणस्य परत्वोपपत्तेः इति।
किञ्चिदपेक्षया सोऽपि परः स्थूलापेक्षया सूक्ष्मत्वात् तत् किं भवति समष्टिलिङ्गशरीरोपहितः हिरण्यगर्भः सूत्रात्मा इति उच्यते। अतः पिण्डापेक्षया स्थूलशरीराद्यपेक्षया तदुपहितादपि अपेक्षया अयं सूक्ष्मशरीरोपहितः परः इति उपपादयितुं शक्यते। प्राणस्य इत्युक्ते हिरण्यगर्भस्य परत्वम् उपपादयितुं शक्यते। पिण्डापेक्षया पिण्डं नाम शरीरं समष्टिस्थूलशरीरोपहितचैतन्यापेक्षया विराडपेक्षया सूक्ष्मशरीरोपहितं चैतन्यं परम् इति तेन अभिप्रायेण परत्वं योजनीयम् इति वदति। समाप्तं, पूर्वपक्षः समाप्तः। इत्येवं प्राप्ते अभिधीयते संगतिः वक्तव्या, पूर्वाधिकरणात् संगतिः वक्तव्या। दृष्टान्तसंगतिः वक्तुं शक्यते इति भाति। रत्नप्रभायां किमस्ति द्रष्टव्यं। पश्यामः, तत्र संगतिः या कापि वक्तुं शक्यते, चिन्ता नास्ति। इत्येवं प्राप्ते अभिधीयते परमेव ब्रह्म इह अभिध्यातव्यम् उपदिश्यते। परब्रह्मैव इह अभिध्यातव्यम् उपदिश्यते। कस्मात्? ईक्षति कर्मव्यपदेशात्। अयं नूतनः हेतुः। ईक्षति कर्मव्यपदेशात्। निर्गुणं ब्रह्मैव इह उपास्यत्वेन स्वीक्रियते। कस्मात् इत्युक्ते ईक्षति कर्मव्यपदेशात्। ईक्षति कर्म इत्युक्ते ईक्षणं प्रति विषयः भवति इत्युक्तं खलु। अस्य उपासनस्य किं फलम् उक्तं? परं पुरुषं पुरुषम् ईक्षते, पुरुषम् ईक्षते इति फलमुक्तं। फलं किमुक्तम् अस्य उपासनस्य? स एतस्मात् जीवघनात् फलम् उपासना फलं किमुक्तं? स एतस्मात् जीवघनात् परात् परं पुरुषम् ईक्षते, साक्षात्कारं प्राप्नोति। परात् परं पुरुषं ईक्षते इत्यनेन साक्षात्कारः उक्तः। मम ज्ञानं प्रत्यक्षज्ञानम् इति एवं वक्तव्यं। तदुक्तमस्ति। तर्हि ईक्षति कर्म इत्युक्ते ईक्षणक्रियायाः कर्म। ईक्षणक्रिया इत्युक्ते प्रत्यक्षज्ञानं, तस्य विषयः, तस्य विषयत्वेन अयम् उपदिश्यते। कः? यः ध्येयः ध्यानं यदा साक्षात्काराय उपदिश्यते तदा समानविषयकत्वम् अपेक्षते खलु। अन्यविषयकध्यानेन अन्यविषयकसाक्षात्कारः इति तु न सङ्गच्छते। तर्हि यद्विषयकं ध्यानं तद्विषयक एव साक्षात्कारः इति वक्तव्यं। तथा सति साक्षात्कारस्य यो विषयः तस्यैव ध्येयत्वं वक्तव्यं। साक्षात्कारस्य को विषयः इत्युक्ते परं ब्रह्मैव विषयः। कथं ज्ञायते? ईक्षति कर्मव्यपदेशात्। प्रत्यक्षज्ञानस्य विषयत्वेन व्यपदिष्टत्वात्। तेन किं भवति इत्युक्ते साक्षात्कारस्य विषयः सः चेत् ध्यानस्यापि विषयः स एव इति निर्णेतुं शक्यते इति अभिप्रायः। परन्तु इदं कथं सिद्ध्यति इति पुनः आलोचनीयं। पश्यामः। भाष्यकारः व्याख्यानं कुर्वन्ति। ईक्षतिर्दर्शनं, दर्शनं व्याप्यम् ईक्षति कर्म। दर्शनं व्याप्यं नाम दर्शनविषयः, व्याप्यं नाम विषयः इत्यर्थः। दर्शनं व्याप्यम् ईक्षति कर्म। अत्र वृत्तिव्याप्यत्वात् इति दृश्यत्वं नाम वृत्तिव्याप्यत्वं, वृत्तिविषयत्वम् इत्यर्थे वृत्तिव्याप्यत्वम् इति लिखन्ति। तथा प्रयोगः अस्ति। दर्शनं व्याप्यम् ईक्षति कर्म। ईक्षति कर्मत्वेन अस्य अभिध्यातव्यस्य पुरुषस्य वाक्यशेषे व्यपदेशो भवति। ईक्षति कर्मत्वेन अस्य अभिध्यातव्यस्य पुरुषस्य वाक्यशेषे व्यपदेशो भवति। स एतस्मात् जीवघनात् परात् परं पुरुषम् ईक्षते इति। तत्र अभिध्यायतेः
अतथाभूतमपि वस्तु कर्म भवति मनोरथकल्पितस्यापि अभिध्यायति कर्मत्वात् ईक्षतेस्तु तथाभूतमेव वस्तु लोके कर्म दृष्टम् इत्यतः परमात्मैव अयं सम्यक् दर्शनविषयीभूतः ईक्षति कर्मत्वेन व्यपदिष्ट इति गम्यते। अवगतं वा किम् उक्तमिति? ध्यानं चेत् तत्र कल्पितमपि वस्तुविषयो भवेत्। ध्यानं कल्पितविषयकमपि भवति अकल्पितविषयकमपि भवति। कल्पितविषयकमेव इति कोऽपि नियमो नास्ति। अकल्पितविषयकमपि ध्यानं भवति, कल्पितविषयकमपि भवति। यथा अहं ब्रह्मास्मि इति कश्चित् ध्यानं करोति चेत् तद् वास्तविकविषयकं, वास्तविकं विषयः। नाम ब्रह्मेत्युपासीत इत्यादौ काल्पनिकं विषयः। एवञ्च ध्यानम् उभयथा दृश्यते। ध्यानस्य कर्म अत एव वास्तविकम् इति नियमो नास्ति। वास्तविकं वा स्यात् अवास्तविकमपि स्यात्, परन्तु ज्ञानस्य कर्म तथा न। ईक्षतिः इत्यनेन दर्शनं साक्षात्कारात्मकं ज्ञानम् उच्यते। तस्य कर्म, तस्य विषयः वास्तविक एव भवति इति कृत्वा एवं तथाभूतमेव वस्तु लोके कर्म दृष्टं। भाष्यस्य अर्थः मया उक्तः, पश्यन्तु पुनः पठामि। तत्र अभिध्यायतेः अतथाभूतमपि वस्तु कर्म भवति ध्यानस्य मनोरथकल्पितस्याप्यभिध्यायति कर्मत्वात्। मनोरथकल्पितम् एवमेव भावनया कल्पितस्यापि ध्यानकर्मत्वं दृश्यते इति कृत्वा ईक्षतेस्तु तथाभूतमेव वस्तु लोके कर्म दृष्टम् इत्यतः परमात्मैवायं सम्यक् दर्शनविषयभूतः ईक्षति कर्मत्वेन व्यपदिष्टः इति गम्यते। अङ्गीकर्तुं शक्यते वा? ज्ञानस्य कर्म प्रत्यक्षस्य कर्म वास्तविकमेव भवेति इति अस्ति वा? शुक्तिरूप्यविषयकं प्रत्यक्षमस्ति, तस्य कर्म भवति रूप्यं, तद् बाध्यं वास्तविकं नास्ति। अस्तु, अन्तःकरणवृत्तिरूपः साक्षात्कारः इति स्वीक्रियते चेत् अन्तःकरणवृत्तिः, तत्र शुक्तिरूप्यविषयकवृत्तिः अविद्यावृत्तिः, अन्तःकरणवृत्तिरूपः साक्षात्कारः प्रमाणजन्यः, प्रमाणजन्यवृत्तिरूपः साक्षात्कारः। तत् प्रातिभासिकं भवेत्। तथा सत्यपि युष्मत्सिद्धान्तरीत्या, अद्वैतसिद्धान्तरीत्या सर्वोपि प्रपञ्चः बाधित एव खलु, ब्रह्मज्ञानेन बाधित एव अन्तःकरणवृत्तेर्विषयः, मिथ्याभूत एव प्रपञ्चः विषयः इति स्थिते अन्तःकरणवृत्तेर्विषयः इति स्वीकारेणापि अबाधितमेव इति परब्रह्मणः साधकं न भवति। यतः व्यावहारिकसत्ताकाः सर्वेपि पदार्थाः, व्यावहारिकसत्ताकाः सर्वेपि पदार्थाः ईक्षणे कर्मभूताः भवन्ति, कर्माणि भवन्ति, विषयभूताः भवन्ति इति स्थिते ईक्षति कर्मत्वमात्रेण कथं परब्रह्म इति निर्णयः? एकः प्रश्नः न लभ्यते, वास्तविकत्वं निर्णयितुं न शक्यते। अयम् एकः प्रश्नः। द्वितीयः प्रश्नः, परब्रह्म न इत्येव निर्णयः स्यात् ईक्षति कर्मत्वे। कुतः? ईक्षति कर्मत्वं नाम दृश्यत्वे पर्यवसितं। दृश्यत्वं, ईक्षति कर्मत्वं दृश्यत्वम् इत्यत्र पर्यवसितं। दृश्यत्वं तु युष्माकं मिथ्यात्वसाधने हेतुः। तर्हि दृश्यत्वात् मिथ्या इत्येव भविष्यति, तर्हि परब्रह्मनिर्णयो न भवति। विशिष्य निर्गुणब्रह्मनिर्णयः अत्र न भवति, निर्गुणब्रह्मविषयकनिर्णयः अपेक्षते, सः अवश्यं न भवति इति एते प्रश्नाः भवन्ति। अत्र समाधानं वक्तव्यम्। अत्र एवं निश्चयः, ईक्षति कर्मत्वं अन्ततो गत्वा अबाध्यविषयकत्वम् अन्तःकरणवृत्तेः, अन्तःकरणवृत्तिरूपसाक्षात्कार एव अत्र विवक्षितः। अविद्यावृत्तिं त्यजतु, अन्तःकरणवृत्तिरेव, अविद्यानिवर्तकवृत्तिः स्वीकर्तव्या। अविद्यानिवर्तकवृत्तिः अन्तःकरणवृत्तिः खलु, अविद्यावृत्तिस्तु अविद्यानिवर्तिका वृत्तिर्नास्ति। तर्हि अविद्यानिवर्तकवृत्तिः अत्र ग्राह्या, अन्तःकरणवृत्तिः। तर्हि अन्तःकरणवृत्ति
रूपस्साक्षात्कारः अत्र ग्राह्यो वर्तते ईक्षति इत्यनेन तस्य अविद्यानिवर्तकवृत्तित्वात् अन्तःकरणवृत्तेः तस्याः अविद्यानिवर्तकवृत्तित्वात् अन्ततो गत्वा किं भवति अबाध्यं विषयः इति वक्तव्यम् अबाध्यमेव किमपि तत्र विषयः इति वक्तव्यं न अबाध्यं वस्तु विषयः इति अवश्यं वक्तव्यं खलु अयं निर्णयः प्रथमतः स्थाप्यताम् तत्र व्यवहारकालीनाबाध्यं वस्तु अपि विषयो भवति न भवति इति न वदामः अन्तःकरणवृत्तेः व्यवहारकालीनाबाध्यं घटपटादिकमपि विषयो भवति न भवति इति न परन्तु अबाध्यत्वं यदि कालत्रयाबाध्यत्वम् आदाय योजयितुं शक्यते तर्हि तदेव वक्तव्यम् अन्तःकरणवृत्तेः अबाध्यं वस्तुविषयः अबाध्यत्वं कालत्रयाबाध्यत्वम् इत्युक्ते कालत्रयाबाध्यवस्तुविषयकत्वं यदि वक्तुं शक्यते तदेव वक्तव्यं तदभावे व्यवहारकालीन अबाध्यं वस्तुविषयः इति वक्तव्यम् इति सम्प्रदायः तथा च सम्प्रदायं नाम एवं सम्प्रदायः इति न इयमेव युक्तिः तथा च इदमत्र विवक्षितम् अत्र किं भवति परं ब्रह्म वा अपरं ब्रह्म वा अपरं ब्रह्म इत्युक्ते किञ्चित् व्यावहारिक पदार्थः इति यतः व्यावहारिक उपाधिविशिष्टरूपेण खलु सः अपरः जातः हिरण्यगर्भः तर्हि अपरब्रह्मविषयिणी वृत्तिः इत्युक्ते सा व्यवहारकालाबाध्यविषयकवृत्तिः भविष्यति न तु कालत्रयाबाध्यविषयकवृत्तिः परब्रह्मपरिग्रहे तु परब्रह्मणः कालत्रयाबाध्यपदार्थत्वात् कालत्रयाबाध्यविषयकवृत्तिः सा उपपादयितुं शक्यते वृत्तिर्नाम साक्षात्कारः एवञ्च साक्षात्कारस्य अबाध्यविषयकत्वे स्थिते अबाध्यविषयकत्वञ्च कालत्रयाबाध्यविषयकत्वम् एव यदि यत्र योजयितुं शक्यते तत्र तदेव ग्राह्यं तदभावे एव अन्यत्र गमनम् इति न्यायमादाय इदं योजनीयं तथा च अत्र अनेन न्यायेन परब्रह्मण एव अत्र ध्येयत्वं यतः परब्रह्मण एव साक्षात्कारविषयत्वं तर्हि तस्यैव उपासनाविषयत्वम् उपासनायाः साक्षात्कारस्य च कार्यकारणभावः अत्र वर्तते इति कृत्वा सामानाधिकरण्यस्य अपेक्षितत्वात् नाम विषयैक्यस्य अपेक्षितत्वात् इति निर्णयो जातः यच्च उक्तं ईक्षणं नाम दृश्यत्वम् ईक्षति कर्मत्वं दृश्यत्वे पर्यवसितं तर्हि विमतं मिथ्या दृश्यत्वात् इत्यत्र दृश्यत्वं परब्रह्मणः अस्ति चेत् मिथ्यात्वमेव सिद्ध्यति अतः परब्रह्मणि दृश्यत्वं न वक्तव्यम् इति चेत् तथा न तत्र हेतोः परिष्कारः विवक्षितः अस्ति दृश्यत्वं केवलं यथाश्रुतं दृश्यत्वं न हेतुः कुतः इत्युक्ते यथाश्रुतस्य दृश्यत्वस्य हेतुत्वे अवश्यं व्यभिचारो भवत्येव शुद्धे ब्रह्मणि व्यभिचारो भवति कुतः इत्युक्ते मिथ्यात्वं साध्यं मिथ्यात्वाभावति शुद्धे ब्रह्मणि अखण्डाकारवृत्तिविषयत्वस्य सत्त्वात् अखण्डाकारवृत्तिविषयत्वं नास्ति वा तर्हि कथम् अविद्यानिवृत्तिः तत्र नास्ति चेत् तद्विषयक अन्तःकरणवृत्त्या खलु तद्विषयक अविद्या निवर्तते इति वक्तव्यं तर्हि अखण्डाकारवृत्तिविषयत्वरूपदृश्यत्वस्य सत्त्वात् तत्र व्यभिचारो भवति तद्वारणाय किं कृतं शब्दाजन्यवृत्तिविषयत्वं दृश्यत्वम् इति परिष्कृतं शब्दाजन्यवृत्तिविषयत्वं शुद्धब्रह्मविषयिणी वृत्तिस्तु तत्त्वमस्यादि वाक्यजन्या वृत्तिः न तु इन्द्रियादिजन्या वृत्तिः खलु शब्दजन्यवृत्तिविषयत्वमेव तत्र अस्ति नास्ति कुत्र अस्ति अबाधितवृत्तिः इति वक्तव्यम् अबाधितविषयकवृत्तिः तत्र बाधितमपि विषयः बाधितं किमपि अविषयी कुर्वति अखण्डाकारवृत्तिः इति अत एव उक्तम् अखण्डाकारवृत्तिविषयत्वं यदा वक्तव्यं तत्र शब्दजन्या एव वृत्तिः सा वक्तव्या किं शब्दजन्या एव वृत्तिः अखण्डाकारवृत्तिः एवं तत्त्वमसि वाक्येन जायते अखण्डाकारवृत्तिः तदस्तु मतान्तरं
भवतु तत्र पश्चात् पश्यामः भामती कारमते किञ्चिदस्ति अस्तु अस्तु तदिदानीं तत्र अन्यः परिष्कारः अपेक्षते एका रीतिः उक्ता इदानीं सर्वम् अत्र न वक्तव्यं तत्र परिष्कारार्थं ग्रन्थाः सन्ति अन्यथा तत्रैव गच्छामः इति तद् मास्तु एवञ्च ईक्षति कर्मव्यपदेशादिति हेतुः साध्यं कथं साधयति इति वक्तव्यं खलु तदुक्तं तावदेव अत्र सिद्धान्तनिश्चयः कथं जायते इत्युक्ते एवमेव अवश्यं कालत्रय अबाध्यं तदपि अत्र ग्रहीतुं शक्यते अत्र परमात्मा ग्रहीतुं न शक्यते इति न ग्रहीतुं शक्यते भवता पृष्टं परिच्छिन्नं फलं श्रूयते इति तस्य पश्चात् उत्तरं वक्ष्यते यदर्थं पूर्वपक्षिणा उक्तम् अत्र परब्रह्म ग्रहीतुं न शक्यते इति यदुक्तं तस्य समाधानं वक्तव्यमेव ननु अभिध्याने परः पुरुषः उक्तः ईक्षणे तु परात् परः कथम् इतरत्र प्रत्यभिज्ञायते इति अत्र पुनः कश्चन क्लेशः अभिध्याने परपुरुषः उक्तः वाक्यं पश्यतु अभिध्याने यः पुनरेतं त्रिमात्रेण ओम् इत्येतेनैव अक्षरेण परं पुरुषम् अभिध्यायीत परपुरुषः अभिध्यातव्यत्वेन उक्तः इदानीं फलवाक्यं पश्यतु स एतस्मात् जीवघनात् परात् परं पुरुषमीक्षते तर्हि परात् परः तत्र साक्षात्कारस्य विषयः परः उपासनस्य विषयः तर्हि कथं तस्य उपासनस्य इदं फलम् इति कथं प्रत्यभिज्ञायते इति भिन्नविषयकत्वम् आगतम् इति शङ्का ननु अभिध्याने परः पुरुषः उक्तः ईक्षणे तु परात् परः कथम् इतरत्र प्रत्यभिज्ञायते इति अत्रोच्यते पुरुषशब्दौ तावद् उभयत्र साधारणौ इति पुरुषशब्दस्तु परपुरुषशब्दौ उभयत्र साधारणौ तद् अतः प्रतिभिज्ञा भवति इति परशब्दः अस्ति परात् परम् इत्यस्ति परशब्दः तत्र अत्रापि अस्ति खलु तत्रापि अस्ति पुरुषशब्दोपि अस्ति एवञ्च परशब्दः पुरुषशब्दस्य उभयत्र अस्ति खलु तावता प्रतिभिज्ञा भवति परादित्यस्य अन्यत्र अन्वयः परात्परः इति न परादित्यस्य पूर्वमन्वयः पश्यतु स एतस्मात् जीवघनात् परात् जीवघनस्य विशेषणं परात् जीवघनात् परं पुरुषमीक्षते इति एवञ्च परात्परः इति कश्चन पदार्थो न परादिति पूर्वत्र योजनीयम् एवञ्च किं जातम् इदानीं परपुरुषशब्दौ पृथक् लब्धौ इदं तत्रापि अस्ति अत्रापि अस्ति तस्मात् प्रतिविज्ञा भवति भिन्नविषयकत्वं नास्ति न चात्र जीवघनशब्देन इदानीं जीवघनशब्दस्य अर्थः विचार्यते जीवघनः स एतस्मात् जीवघनात् इत्यस्ति किल सः कः इति न चात्र जीवघनशब्देन प्रकृतः अभिध्यातव्यः परपुरुषः परामृश्यते पश्यतु जीवघनशब्देन अभिध्यातव्यः परः पुरुषः न परामृश्यते येन तस्मात् परात् परः अयम् ईक्षितव्यः पुरुषः अन्यः स्यात् अत्र जीवघनः इति शब्देन हिरण्यगर्भः उच्यते जीवघनः इति शब्देन हिरण्यगर्भः उच्यते न तु परमात्मा यदि जीवघनः इति शब्देन परमात्मा उच्येत तर्हि ततः अन्यः परपुरुषः स्यात् परः पुरुषः अत्र वाक्यं पश्यतु स एतस्मात् जीवघनात् इति अस्ति किल अत्र जीवघनशब्देन यदि परमात्मा उच्येत तर्हि परात् जीवघनात् परं पुरुषम् इत्युक्ते अन्यम् इत्यर्थः स्यात् तर्हि परं पुरुषमीक्षते इत्युक्ते पुरुषयः पुरुषः परः जीवघनापेक्षया अन्यः जीवघनशब्देन निर्दिष्टः यः तदपेक्षया अन्य एव जीवघनशब्देन परमात्मा निर्दिष्टः स्यात् तर्हि अयम् अन्यः स्यात् परः पुरुषः इत्युक्ते सः अन्यः स्यात् परन्तु तथा न जीवघनशब्देन कः उच्यते जीव एव जीवः नाम सामान्यजीवो न हिरण्यगर्भः सः जीवघनः समष्टिलिङ्गशरीरोपहितः खलु तर्हि घनो नाम समुदायः सकलजीवसमुदायात्मकः सः तथा अतः जीवघनः इत्युच्यते कस्तर्हि जीवघनः इति
कस्तर्हि जीवघनः इति उच्यते घनो मूर्तिः जीवलक्षणो घनः जीवघनः जीवलक्षणो घनः जीवात्मकः घनः समुदायपदार्थः कः हिरण्यगर्भः इति सैन्धव खिल्यवत् यः परमात्मनो जीवरूपः खिल्यभावः उपाधिकृतः परश्च विषयेन्द्रियेभ्यः सः अत्र जीवघनः इति सः परो भवति परात् जीवघनादित्यस्ति तत्रापि तस्यापि एकं विशेषणं परं सोऽपि परः सोऽपि कस्माच्चित् परः सामान्यजीवापेक्षया परः अथवा तदीय शरीरकारणकार्यकारणसङ्घादिभ्यः परः बहुविधं तस्य परत्वं वक्तुं शक्यते एवञ्च किं जातं तस्यापि परत्वं विशेषणम् अस्यापि परमात्मनोपि परत्वं विशेषणमस्ति तत् प्रकारान्तरेण योजनीयं तावदेव जीवघनः इति शब्दः अस्ति किल अत एव जीवशब्दः वर्तते जीवशब्दस्य विद्यमानत्वादेव तत्र परमात्मा इति न ग्राह्यः तत् स्पष्टम् इति कृत्वा जीवरूपः खिल्यभावः उपाधिकृतः सङ्घातभावः किं पिण्डीभावः इति उच्यते खलु तद्वत् उपाधिकृतः परश्च विषयेन्द्रियेभ्यः परश्च सः भवति सः अत्र जीवघनः सः इत्युक्ते हिरण्यगर्भः अत्र जीवघनः विवक्ष्यते तर्हि तदपेक्षया परमात्मा इतोपि परः इति निर्गुणपरमात्मा परः इति अवश्यं वक्तुं शक्यते इति एका व्याख्या अपर आह किम् आह इत्युक्ते अस्यैव जीवघनशब्दस्य अन्यमर्थमाह जीवघनशब्दस्य ब्रह्मलोकः इत्यर्थः कथम् इत्युक्ते किञ्चित् धर्मिपर्यन्तं गन्तव्यं तावदेव जीवानां घनः मूर्तिः यस्मिन् लोके जीवानां घनः जीवानां घनीभूता मूर्तिः हिरण्यगर्भात्मकः यस्मिन् लोके कस्मिन् लोके ब्रह्मलोके तस्मात् सः ब्रह्मलोकः बहुव्रीहिविग्रहेण अत्र जीवघनशब्दार्थः इति वक्तुं शक्यते तस्मात् ब्रह्मलोको वा जीवघनशब्देन उच्यते इत्यस्तु इति व्याख्यान्तरं किमर्थं तत्र श्रवं कृत्वा तावत्पर्यन्तं ब्रह्मलोकपर्यन्तं शब्दः किमर्थं नीयते बहुव्रीहिम् उक्त्वा इत्युक्ते तेषाम् अन्यः अभिप्रायः तत्र पूर्वोपस्थितं ग्राह्यम् इति य एतस्मात् स एतस्मात् इत्यस्ति खलु स एतस्मात् जीवघनात् एतस्मात् इति एतच्छब्दः वर्तते पूर्वप्रकृतस्य ग्रहणं करोति एतच्छब्दः पूर्वप्रकृतं किमस्ति इत्युक्ते स सामभिरुन्नीयते ब्रह्मलोकम् इति वाक्यं स सामभिरुन्नीयते ब्रह्मलोकं स एतस्मात् ब्रह्मलोकात् इति लभ्यते खलु तर्हि एतस्मात् जीवघनात् इत्युक्ते ब्रह्मलोकात् जीवघनात् सामानाधिकरण्यं ब्रह्मलोक एव जीवघनः इत्येवं व्याख्यानं कर्तव्यम् इति अस्तु यत्किमपि भवतु तत्र भाष्यकाराणां विशिष्य पक्षद्वयेपि आदरविशेषो नास्ति यथा कथञ्चित् स्वीक्रियताम् इति इत्येव अपर आह स सामभिरुन्नीयते ब्रह्मलोकम् इत्यतीत अनन्तरवाक्यनिर्दिष्टो यो ब्रह्मलोकः परश्च लोकान्तरेभ्यः परः भवति ब्रह्मलोकः उत्कृष्टः इति सोऽत्र जीवघनः उच्यते जीवानां हि सर्वेषां करणपरिवृतानां सर्वकरणात्मनि हिरण्यगर्भे ब्रह्मलोकनिवासिनि सङ्घातोपपत्तेः भवति ब्रह्मलोको जीवघनः अयं सङ्घातात्मकः इति वक्तुं शक्यते ब्रह्मलोकनिवासी हिरण्यगर्भः ब्रह्मलोकनिवासिनि हिरण्यगर्भे सर्वेषां जीवानां सङ्घातभावः उपपद्यते स च ब्रह्मलोकवासी इति कृत्वा सः अस्मिन् इति व्युत्पत्त्या ब्रह्मलोकः ग्रहीतुं शक्यते जीवानां करणैः परिवृतानां करण उपहितानां स्वकीयकार्यकरण उपहितानां सर्वेषां जीवानां सर्वकरणानां तेषां यानि करणानि तानि सर्वाण्यपि हिरण्यगर्भस्य उपाधिभूतानि भवन्ति येषां यावन्तो जीवाः तेषां यावन्ति कार्यकरणानि भवन्ति अथवा करणानि भवन्ति शरीरं त्यज्यताम् अतः करणमित्युक्तं शरीरं स्थूलशरीरं त्यज्यताम् अतः हे विराट्पुरुषस्य उपाधिः अतः
सर्वेषां यानि करणानि इन्द्रियादीनि मनश्च सूक्ष्मशरीरम् इत्युक्ते करणानि इत्येव तत्सर्वं यस्य उपाधिः सः खलु हिरण्यगर्भः तदेव उच्यते जीवानां सर्वेषां करणपरिवृतानां सर्वकरणात्मनि हिरण्यगर्भे सर्वकरणोपाधिके हिरण्यगर्भे ब्रह्मलोकनिवासिनी विशेषणं सङ्घातोपपत्तेः सङ्घातः उपाधिभावः अथवा समुदायत्वं समुदायः उपपद्यते उपाधित्वेन समुदायः उपपद्यते सर्वाणि अत्र हिरण्यगर्भस्य उपाधित्वेन समुदितानि इति कृत्वा ब्रह्मलोको जीवघनः तस्मात् परः यः परमात्मा ईक्षणकर्मभूतः स एव अभिध्यानेपि कर्मभूत इति गम्यते एवं पुरुषमिति च विशेषणं परमात्मपरिग्रहे एव अवकल्पते परो हि पुरुषः परमात्मैव भवति यस्मात् परं किञ्चिदन्यं नास्ति यस्मात् परं किञ्चिदन्यं नास्ति स एव खलु परशब्दस्यापि मुख्यार्थो वक्तव्यः अन्यथा इदानीम् आपेक्षिकं परत्वमादाय योजनीयं तदा अगत्या योजयितुं शक्यते परन्तु सत्यां गतौ किमर्थं तथा योजनीयम् अतः यस्मादन्यः परो नास्ति स एव परः पुरुषः पुरुष इति चेतनपर्यायः इति वक्तव्यं तर्हि तत् परमात्मना एव घटते इति च युज्यते इति परो हि पुरुषः परमात्मैव भवति यस्मात् परं किञ्चित् नास्ति पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः इति च श्रुत्यन्तरात् कठोपनिषद्वाक्यं परञ्चापरञ्च ब्रह्म यदोङ्कारः इति किमस्ति विभज्य अनन्तरमेव ओङ्कारेण परं पुरुषमभिध्यातव्यं ब्रुवन् परमेव ब्रह्म परं पुरुषं गमयति इति पश्यतु परञ्चापरञ्च ब्रह्म यद् ओङ्कारः इति विभज्य विभागं कृत्वा ओङ्कारः उभयत्रापि आलम्बनं भवति इत्यर्थः परब्रह्मध्याने अपरब्रह्मध्याने च ओङ्कारः आलम्बनं भवति इत्यर्थः एवं विभागं कृत्वा द्वयोरपि विशेषं तद् आलम्बनत्वेन ओङ्कारं प्रदर्श्य परञ्च अपरञ्च ब्रह्म यद् ओङ्कारः इति च विभज्य अनन्तरमेव ओङ्कारेण परं पुरुषमभिध्यातव्यं पश्यतु इत्युक्ते कः ग्राह्यः परमात्मा एव ग्राह्यः परञ्च अपरञ्च ब्रह्म इत्यस्ति उपक्रमवाक्ये तत्र परं ब्रह्म इत्युक्ते कः परमात्मा अपरं ब्रह्म इत्युक्ते कः अस्मिन् विषये भवतः अभिप्रायभेदो नास्ति तर्हि परञ्च अपरञ्च ब्रह्म ओङ्कारे ध्यातुं शक्यते इत्युक्त्वा परं पुरुषम् इति यदा अग्रिमवाक्ये आयाति तर्हि परमात्मा एव खलु ग्राह्यः इति परं च अपरञ्च ब्रह्म यदोङ्कारः इति विभज्य अनन्तरमेव परं अभिध्यायीता इति यदा उच्यते तर्हि परमात्मा इत्येव लभ्यते इति परं पुरुषम् अभिध्यातव्यं ब्रुवन् परमेव ब्रह्म पुरुषं गमयति परमेव ब्रह्म परं पुरुषं गमयति परं पुरुषं परमेव ब्रह्म गमयति इत्युक्ते परः पुरुषः परं ब्रह्मैव इति बोधयति परं पुरुषं परमेव ब्रह्म गमयति यथा पादोदरस्त्वचा मुच्यते एवं ह वै स पाप्मना विनिर्मुच्यते इति पाप्मविनिर्मोकफलवचनं परमात्मानम् इह अभिध्यातव्यं सूचयति इदञ्च फलान्तरवचनं पादोदरः यथा त्वचा विनिर्मुच्यते पादोदरः सर्पः सः त्वचा विनिर्मुच्यते तस्य त्वक् यदा तत्र उपयोगशून्या भवति सा त्वचं त्यक्त्वा अग्रे गच्छति एवमेव उदाहरणं दत्वा किं वदति यथा पादोदरस्त्वचा विनिर्मुच्यते एवं ह वै स पाप्मना विनिर्मुच्यते सः साक्षात्कारवान् परमात्मसाक्षात्कारवान् पाप्मना विनिर्मुच्यते पापमोक्षं प्राप्नोति पापात् मुक्तो भवति इति उच्यते खलु इदमपि परब्रह्मोपासनस्य फलमिति कृत्वा परब्रह्मसाक्षात्कारस्य फलमिति कृत्वा परमात्मनः उपास्यत्वं सूचयति अथ यदुक्तं परमात्माभिध्यायिनः
न देशपरिच्छिन्नं फलं युज्यते इति परमात्माभिध्यायिनः देशपरिच्छिन्नं फलं न युज्यते इति यदुक्तं तत् सम्यक् न। अत्र उच्यते त्रिमात्रेण ओङ्कारेण अवलम्बनेन त्रिमात्रेण ओङ्कारेण आलम्बनेन परमात्मानम् अभिध्यायतः फलं ब्रह्मलोकप्राप्तिः क्रमेण च सम्यक् दर्शनोत्पत्तिः इति अभिप्रायमेतद् भविष्यति इत्यदोषः। पश्यतु, क्रममुक्त्यभिप्रायेण इदं योजनीयम्। अत्र परिच्छिन्नं फलं परमात्मसाक्षात्कारः इत्युक्ते सत्यं, परमात्मसाक्षात्काराय लोकान्तरं न गन्तव्यम् इति उच्यते, परन्तु परमात्मसाक्षात्काराय अपि कदाचित् लोकान्तरं गन्तव्यं भवति। कदा? उपासनद्वारा परमात्मसाक्षात्काराय। तत्र यत् साङ्ख्यैः प्राप्यते स्थानं तद् योगैरपि गम्यते इति साङ्ख्यमार्गः योगमार्गः यथा उक्तः, तत्र साङ्ख्यमार्गेण तत्त्वनिर्णयद्वारा यदा विरक्तो भूत्वा साक्षात्कारं प्राप्नोति तत्र अदृष्टद्वारा इति न, तत् दृष्टं फलं, तर्हि अत्रैव तत् अत्र ब्रह्म समश्नुते इति तत्र युज्यते। इदं तु उपासनं खलु विहितम्, उपासनं तु अदृष्टद्वारा एव कार्यं करोति इति कृत्वा इदम् अदृष्टं साक्षात् किं करोति? उपासनमिति कृत्वा निर्गुणस्य ब्रह्मणः उपासनमेव इदं, तथापि निर्गुणस्य ब्रह्मणः इदम् उपासनं किं करिष्यति इत्युक्ते तं लोकान्तरं नयति अदृष्टद्वारा ब्रह्मलोकं गत्वा तत्र पुनः कृतश्रवणनिधिध्यासनः श्रवणमनननिधिध्यासनः विरक्तो भूत्वा निर्गुणब्रह्मसाक्षात्कारं प्राप्स्यति इत्येव अभिप्रायः। एवञ्च निर्गुणब्रह्मसाक्षात्कारं प्राप्स्यति वा इत्युक्ते प्राप्स्यति, परन्तु उपासनं यत्र तत्र उपायत्वेन उच्यते तत्र उपासनं साक्षात् उपायो न भवति। ज्ञानेन तत्र अविद्यानिवृत्तकसाक्षात्कारः उत्पन्नश्चेत् सः अत्रैव भवितुमर्हति, तत्त्वज्ञानद्वारा तत्त्वनिश्चयद्वारा। इदानीं उपासनद्वारा खलु अत्र वक्तव्यम्। उपासनद्वारा किं भवति? उपासनद्वारा साक्षात्कारो भवति वा? न भवति। उपासनस्य साक्षात्कारफलकत्वम् अदृष्टद्वारा वक्तव्यम्। अदृष्टद्वारा साक्षात्कारफलकत्वं नाम तत् किं भवति? साक्षात्कारं प्रति उपासनस्य कारणत्वं नास्ति भोः। उपासनस्य तज्जन्य अदृष्टद्वारा साक्षात्कारं प्रति कारणत्वं तु नास्ति। साक्षात्कारो नाम प्रमा अखण्डाकारवृत्तिः, तत्प्रति प्रमाणानामेव कारणत्वं वक्तव्यं। प्रमाणजन्यः सः वक्तव्यः, न तु उपासनजन्यः। तर्हि उपासनं किं करोति इत्युक्ते अदृष्टद्वारा तादृशसाक्षात्कारं प्राप्तियोग्यं ब्रह्मलोकं नयति। तत्र नियमेन सह साक्षात्कारो भवति इति कृत्वा ब्रह्मलोकं नयति इत्येव। इति कृत्वा परम्परया उपासनस्य अत्र साक्षात्कारं प्रति कारणत्वं साक्षात्कारप्रयोजकत्वमस्ति इत्यभिप्रायेण अत्र योजनं कर्तव्यमस्ति। तथा च ब्रह्मलोकं गच्छति इत्येतावन्मात्रेण इदं परब्रह्मोपासनं न इति वक्तुं न शक्यते। ब्रह्मलोकं गच्छतु, सगुणब्रह्मोपासनानामपि बहूनां ब्रह्मलोकप्राप्तिः उक्तमस्ति। अहङ्ग्रहोपासनानां तत्र सर्वत्र सः ब्रह्मलोकं गत्वा एव ब्रह्मोपासनमेव निर्गुणसाक्षात्कारं पश्चात् प्रमाणपर्यालोचनेन प्राप्नोति इत्येव वक्तव्यम्। न हिरण्यगर्भोपासनेन ब्रह्मलोकं गतस्य भवेत् न भवेत् न ब्रह्मलोकं गन्तुं शक्यते, परन्तु अत एव तया युक्त्या अत्र निर्णयो न कृतः। ब्रह्मलोकं गच्छति इति कृत्वा परं ब्रह्मोपासनमिति नोच्यते। तावदेव विरोधो नास्ति, तावदेव परब्रह्मैव अत्र उपास्यमित्यत्र निर्णयः बहुभिः प्रकारैः। सम्यक् सः अपेक्षते। किं फलस्य?
ब्रह्म यदि परब्रह्म यदि उपासनीयं तर्हि फलमपि तद्वदेव वक्तव्यम् अन्यथा किञ्चित् अपरब्रह्मस्य ब्रह्मणा उपासनं यदि क्रियते तर्हि फलमपि निकृष्टमेव भवति उत्कृष्टं न भवति खलु निर्गुण अन्यथा कः महान् यत्नं करोति महत् यत्नं करोति परब्रह्म उपासनेन महान् यत्नः अपेक्षते खलु अस्माकं सगुणेनैव अपरब्रह्मण उपासनेनापि तदेव फलं लभ्यते चेत् इदमेव खलु करोति अत्र परब्रह्म इत्यस्य परब्रह्म कः प्रश्नः इति नावगम्यते प्रश्नः सम्यक् कर्तव्यः अन्यथा कथम् उत्तरं वक्तुं शक्यते उपासनस्यापि ब्रह्मलोकप्राप्तिरेव फलं परब्रह्मोपासनस्यापि ब्रह्मलोकप्राप्तिरेव फलम् इत्युक्तौ फले वैषम्यं नास्ति खलु अस्ति वैषम्यं यतः परब्रह्मोपासनेन परब्रह्म साक्षात्कारो भवति तादृशं फलम् उच्यते खलु अत्र दृष्टद्वारा भवति नियमेन ब्रह्मसाक्षात्कारप्राप्तियोग्यं ब्रह्मलोकं प्रापयति तथा अयं विशेषः अस्ति अन्यस्य तु तथा नियमो नास्ति साक्षात्कारनियमो नास्ति परब्रह्मोपासनेन वा परब्रह्मोपासनेन इत्येव भोः सगुणब्रह्मोपासनेन वा भवतु निर्गुणब्रह्मोपासनेन वा भवतु यः ब्रह्मलोकं गतः तस्य निर्गुणब्रह्मसाक्षात्कारद्वारा मुक्तिर्भवति इति नियमो वर्तते अयमेव क्रममुक्तिः इति इयमेव उच्यते अन्येनापि केनचित् उपासनेन ब्रह्मलोकं गन्तुं शक्यते परन्तु ब्रह्मसाक्षात्कारो भवति इति नियमो नास्ति तस्मात् विशेषः आगतः अतः ब्रह्मलोकं गच्छति इत्येतावन्मात्रेण परं ब्रह्म न अत्र सा परब्रह्मसाक्षात्कारो नायम् इति वक्तुं न शक्यते तत्र गत्वापि क्रमेण निर्गुणपरब्रह्मसाक्षात्कारो भवति तत्र गन्तव्यम् आपतितम् इत्युक्ते कुतः उपासनफलं तत् अदृष्टद्वारा यत् फलं तत् प्राप्तव्यम् इति कृत्वा तावदेव आम् सर्वपाप्मविनिर्मोकः रूपं फलं परमात्मा साक्षात्कारस्य फलं पुण्यस्यापि उपलक्षणं साक्षात्कारेण इति ब्रह्मलोकप्राप्तिमात्रेण सकलपापविनिर्मोको भवति इति न तत्र गत्वा अयं साक्षात्कारं च प्राप्नोति किल साक्षात्कारेण एतद्भवति इत्येव आशयः तावदेव अस्तु।